नमः। दशमीकक्ष्यायाः मणिकासंस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं तृतीयाभ्यासस्य प्रथमं भागं पठामः। अस्मिन् अभ्यासे समासविषये पठामः। मित्राणि, चित्राणि दृष्ट्वा निम्नलिखितानि वाक्यानि पठामः। जनाः देशभक्तं पूजयन्ति। जनाः कं पूजयन्ति? जनाः देशभक्तं पूजयन्ति। जनाः कस्य भक्तं पूजयन्ति? जनाः देशस्य भक्तं पूजयन्ति इति। प्रथमस्य प्रश्नस्य उत्तरे देशभक्तम् इति एकपदम् अस्ति, परन्तु द्वितीयस्य प्रश्नस्य उत्तरे देशस्य भक्तम् इति पदद्वयं वर्तते। देशभक्तम् इति एकं पदं देशस्य भक्तम् इति पदद्वयस्य योजनेन भवति। यदा अनेकेषां पदानाम् एकं पदं भवति तदा समस्तपदम् इति कथ्यते। यथा उपरि दत्ते उदाहरणे देशभक्तम् इति। अत्र देशस्य भक्तम् इति पदद्वयस्य एकं पदं कृतम् अस्ति। यदा समस्तपदे विद्यमानानि पदानि पृथक् पृथक् लिख्यते तदा विग्रहः इति कथ्यते। यथा देशभक्तम् इति एकपदस्य देशस्य भक्तम् इति पदद्वयं कृतम् अस्ति। एवमेव वृक्षारूढाः वानराः कूर्दन्ते इति वाक्यम् अस्ति। कीदृशाः वानराः कूर्दन्ते? वृक्षारूढाः वानराः कूर्दन्ते। कम् आरूढाः वानराः कूर्दन्ते? वृक्षम् आरूढाः वानराः कूर्दन्ते। अत्र वृक्षारूढाः इति समस्तं पदं वर्तते। वृक्षम् आरूढाः इति विग्रहपदं वर्तते। वृक्षम् आरूढाः इति पदद्वयस्य संयोजनेन वृक्षारूढाः इति एकं पदं भवति। एवमेव वृक्षपतितानि आम्राणि पक्वानि इति वाक्यम् अस्ति। कीदृशानि आम्राणि पक्वानि? वृक्षपतितानि आम्राणि पक्वानि। कस्मात् पतितानि आम्राणि पक्वानि? वृक्षात् पतितानि आम्राणि पक्वानि। अत्र वृक्षपतितानि इति समस्तं पदं वर्तते। वृक्षात् पतितानि इति विग्रहपदं वर्तते। वृक्षात् पतितानि इति पदद्वयस्य संयोजनेन वृक्षपतितानि इति एकपदम् अभवत्। बालकाः क्रीडाक्षेत्रे क्रीडन्ति इति वाक्यम् अस्ति। बालकाः कुत्र क्रीडन्ति? बालकाः क्रीडाक्षेत्रे क्रीडन्ति इति। बालकाः कस्याः क्षेत्रे क्रीडन्ति? बालकाः क्रीडायाः क्षेत्रे क्रीडन्ति इति। अत्र क्रीडाक्षेत्रे इति समस्तपदं वर्तते। क्रीडायाः क्षेत्रे इति विग्रहपदं वर्तते। क्रीडायाः क्षेत्रे इति पदद्वयस्य संयोजनेन क्रीडाक्षेत्रे इति एकपदं भवति। अत्र वयं पश्यामः यत् उपरि लिखितेषु स्थूलपदानां निर्माणं पदद्वयं योजयित्वा कृतम्। अस्याः प्रक्रियायाः नाम एव समासः इति
कथ्यते। पुनः विचारयामः यत् समासः इति पदेन कः अभिप्रायः? अनेकानि पदानि योजयित्वा एकस्य पदस्य निर्माणस्य प्रक्रिया समासः इति मन्यते। यथा वृक्षस्य मूलं वृक्षमूलम् इति। अत्र ध्यातव्यं यत् समासः प्रायः संज्ञा-सर्वनामादिपदानां मध्ये भवति। समासः युगपत् द्वयोः पदयोः भवति। यथा चोरात् भयम् इति चोरभयम्। अधुना किञ्चित् अग्रिमम् अभ्यासं कुर्मः। उदाहरणम् अनुसृत्य अधोदत्तानां समस्तपदानां विग्रहं लिखामः। समस्तपदानि विग्रहपदानि। देशभक्तं देशस्य भक्तम् इति। वृक्षारूढाः वृक्षम् आरूढाः इति। वृक्षपतितानि वृक्षात् पतितानि इति। क्रीडाक्षेत्रे क्रीडायाः क्षेत्रे इति। अतः स्पष्टमेव अस्ति यत् अनेकानि पदानि योजयित्वा एकस्य पदस्य निर्माणस्य प्रक्रिया समासप्रक्रिया कथ्यते। संयुक्तपदं समस्तपदं कथ्यते। पृथक् पृथक् रूपे स्थितानि पदानि विग्रहपदानि कथ्यन्ते। इदानीम् अधोलिखितैः समस्तपदैः सह विग्रहान् मेलयामः। अत्र एकस्मिन् पक्षे समस्तपदानि सन्ति, अपरस्मिन् पक्षे विग्रहपदानि प्रदत्तानि सन्ति। विग्रहपदानि अव्यवस्थितानि सन्ति। अतः व्यवस्थितानि विग्रहपदानि समस्तपदैः सह मेलयामः। समस्तपदानि सम्पूर्णघटः, वृक्षमूलं, कार्यनिपुणः, प्रतिदिनं, नीलकमलं, पीताम्बरः, विद्याहीनः। विग्रहपदानि विद्ययाहीनः, नीलं कमलं, सम्पूर्णः घटः, पीतानि अम्बराणि यस्य सः, वृक्षस्य मूलं, कार्येषु निपुणः, दिनं दिनं प्रति। अधुना विग्रहपदानि समस्तपदैः सह मेलयामः। सम्पूर्णघटः इत्यस्य विग्रहपदं वर्तते सम्पूर्णः घटः इति। वृक्षमूलम् इत्यस्य विग्रहपदं वर्तते वृक्षस्य मूलम् इति। कार्यनिपुणः इत्यस्य विग्रहपदं वर्तते कार्येषु निपुणः इति। प्रतिदिनम् इत्यस्य विग्रहपदं वर्तते दिनं दिनं प्रति इति। नीलकमलम् इत्यस्य विग्रहपदं वर्तते नीलं कमलम् इति। पीताम्बरः इत्यस्य विग्रहः वर्तते पीतानि अम्बराणि यस्य सः इति। विद्याहीनः इत्यस्य विग्रहपदं वर्तते विद्ययाहीनः इति। किञ्चित् अभ्यासं कुर्मः। अधुना अधोलिखितानि विग्रहपदानि योजयित्वा समस्तपदानि रचयामः। समस्तपदे पूर्वपदस्य विभक्तेः वचनस्य च लोपः भवति इति स्मरणे भवेत्। यथा कर्मणि कुशलः इति विग्रहवाक्यं वर्तते। अस्य समस्तपदं किं भवति? कर्मणि कुशलः इत्यस्य समस्तपदं कर्मकुशलः इति भवति। अग्रिमं विग्रहपदं वर्तते प्रजानां पालकः इति। अस्य समस्तपदं किं भवति? प्रजानां पालकः इत्यस्य समस्तपदं भवति प्रजापालकः इति। अग्रिमं विग्रहपदं वर्तते रघोः वंशः इति। अस्य समस्तपदं किं भवति? रघोः वंशः
इत्यस्य समस्तपदं भवति रघुवंशः इति। अग्रिमं विग्रहपदं वर्तते कुमारस्य सम्भवः इति। अस्य समस्तपदं किं भवति? कुमारस्य सम्भवः इत्यस्य समस्तपदं भवति कुमारसम्भवः इति। अग्रिमं विग्रहपदं वर्तते राष्ट्रपतेः भवनम् इति। अस्य समस्तपदं किं भवति? राष्ट्रपतेः भवनम् इत्यस्य समस्तपदं भवति राष्ट्रपतिभवनम् इति। अतः वक्तुं शक्यते यत् अनेकानां पदानां संयोजनमेव समासः इति कथ्यते। यथा देशभक्तः इति। समस्तपदानां पृथक्करणं विग्रहः इति कथ्यते। यथा देशस्य भक्तः इति। अत्र ध्यातव्यं यत् समासः कदा कुत्र च भवति? समासः प्रायः संज्ञासर्वनामादिपदानां मध्ये भवति। क्वचित् क्रियापदानां मध्ये अपि समासः भवति। पदद्वयस्य अथवा अनेकपदानां समासः अर्थानुसारं भवति। समासे प्रथमं पदं पूर्वपदम् इति कथ्यते। अन्यानि च उत्तरपदानि इति कथ्यन्ते। यथा वृक्षस्य मूलम् इति पदे वृक्षस्य इति पूर्वपदम् अस्ति। मूलं च उत्तरपदम्। अधुना समासः इति तृतीयाभ्यासस्य प्रथमः भागः समाप्तः भवति। तृतीयाभ्यासस्य द्वितीये भागे वयं समासस्य भेदान् पठिष्यामः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।